त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। श्री गुरुगणपतिभ्यां नमः। नमः सभाजी। सर्वादौ क्षेत्राधिदेवतां शारदाम्बां नमस्कृत्य उभय जगद्गुरुचरणारविन्देषु प्रणतिततीः समर्पयामि। केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री राजीव गांधी परिसरे दिनद्वयात्मिका संस्कृत कथालेखन विषयिणी कार्यशाला संयोजिता इति वयं सर्वे जानीमः एव। या च कार्यशाला ह्यः प्रातः अत्रैव आचार्याणां विश्वास दंपति करकमलाभ्यां समुद्घाटिता। सा च कार्यशाला एतावत् कालपर्यन्तम् अनेकेषां विदुषां वैदुष्यपूर्ण व्याख्यानेन परिपूर्णताङ्गता। सा च कार्यशाला अद्य अधुना परिसमाप्तिमेति। अतः अन्तिमे घट्टे वयम् अस्याः कार्यशालायाः समारोपण समारोह कार्यक्रमे इदानीं स्मः। सर्वादौ सर्वेभ्यः स्वागतं व्याहर्तुमिच्छामि। अस्याः कार्यशालायाः समारोपण समारोह कार्यक्रमे आध्यक्षपदम् अलङ्कुर्वन्तु इति सर्वादौ अस्माकं परिसरीय निदेशकवर्यान् आचार्यान् हंसधर झा महाभागान् सम्प्रार्थये। अस्य कार्यक्रमस्य मुख्य अतिथिरूपेण अस्माभिः सम्प्रार्थिताः बहुदूरात् समायाताश्च सन्ति आचार्याः जनार्दन हेगडे वर्याः। तानपि अहं सम्प्रार्थये अस्य कार्यक्रमस्य शोभां वर्धयन्तु, अस्मान् अनुगृह्णन्तु इति च। एवमेव कार्यशालायाः मुख्य संयोजकवर्यान् आचार्यान् डॉक्टर नारायण वैद्यवर्यांश्च सम्प्रार्थये वेदिकाम् आगत्य अलङ्कुर्वन्तु, अस्य कार्यक्रमस्य शोभाञ्च वर्धयन्तु इति। अध्यक्षवर्याणाम् अनुज्ञया कार्यक्रमस्य अग्रे सञ्चालनं चिकीर्ष्यामि। मङ्गलस्य निर्विघ्नपरिसमाप्तिं प्रति कारणत्वं सर्वैरपि स्वीक्रियते। अतः अस्यापि कार्यक्रमस्य निर्विघ्नेन परिसमाप्तिं कामयमानः सर्वादौ मङ्गलाचरणार्थम् अस्मत्परिसरीय शिक्षाशास्त्रविभागच्छात्रम् आयुष्मन्तं माधवम् आह्वयामि। सर्वेभ्यः मे प्रणामः। श्रितकमलाकुचमण्डल धृतकुण्डलये कलितललिता वनमाल जय जय देव हरे। कलितललिता वनमाल जय जय देव हरे। दीनमणिमण्डल मण्डनये भवखण्डनये मुनिजनमानसहंस जय जय देव हरे। कालिय विषधर गंजन जनरंजनये जनरंजनये
यदुकुलनलिनदिनेषु जय जय देव हरे यदुकुलनलिनदिनेषु जय जय देव हरे अमल कमल दललोचना भवमोचनाय त्रिभुवन भवन निधान जय जय देव हरे जनक सुताकृत भूषण जित दूषणये जित दूषणये समर शमित दशकंठ जय जय देव हरे अभिनव जलधर सुंदर धृत मंदरये श्रीमुख चंद्र चकोर जय जय देव हरे श्रीमुख चंद्र चकोर जय जय देव हरे जय जय देव हरे जय जय देव हरे बहुत बहुत धन्यवाद मंगलाचरणं कृतवते ज्योतिर्विदे आयुष्मते माधवाय साधुवादाः। अधुना अस्माकं कार्यक्रमस्य कश्चन क्रमः अनुसर्यमाणः अस्ति, अतः कुलगीतस्य गानं प्रसार्यते। वयं सर्वे उत्थाय कुलगीतं शृणुमः, संस्थायाः गौरवमपि समर्पयामः। विराजते नवभास्करः ज्ञानप्रभावितः सदा विराजते नवभास्करः केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत विश्वविद्यालय प्राचीनबोधपरं परं संभाको बुधपण्डितो नवशोधबोधपरं परं परिभारतेऽपि च पण्डितः वेदान्तवेदपुराणदर्शनशास्त्रसुधाकरः केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत विश्वविद्यालय विविधाधुनिक संसाधनैः सुरम्यकले वदो नाना परिसरो भारते भरते प्रशस्त यशः यो जानः स नो महानिति घोषपोषणतत्परः केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत विश्वविद्यालय दृष्टिशक्ति समुचितो नवयोजना परियोजनो नवनीतिरीति समुन्नतो नवकल्पना रचनाचनः नवनोपदक्तिविभासितो गुरुवाक्विलासमनोहरः केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत
वेदोऽखिलो धर्ममूलं स्मृतिशीले च तद्विताम् इत्युक्तिं वयं सर्वे जानीमः। अस्याः उक्तेः तात्पर्यमस्ति सर्वस्यापि धर्मस्य मूलभूता श्रुतिः इति। परन्तु अहम् एवं जानामि, न केवलं धर्मस्य, अस्माभिः यद्यत् क्रियते कार्यं तत् सर्वस्यापि मूलभूतं भवति, परमं प्रमाणं श्रुतिरेव। अतः वैदिकी परम्परा या वर्तते तत्र देवादिपूजनार्थं कश्चन क्रमः विहितः अस्ति। तत्र वयं तदेव क्रमम् अनुसृत्य देवपूजादिकं कुर्मः, अतिथीनां सत्कारञ्च कुर्मः। तत्र च क्रमः आदौ आवाहनम्, अनन्तरम् आसनादिकल्पनं, ततः परमेव स्वागतस्य विधानमस्ति। अतः तत् क्रमप्राप्तं स्वागतमिदानीं सर्वेषां कृते व्याहर्तव्यमस्ति। सर्वादौ अस्माकं निदेशकाः, परिसरस्य निदेशकाः, आचार्याः, हंसधर झा महाभागाः अस्य कार्यक्रमस्य आध्यक्षस्थानम् ऊढ्वा अस्मान् अनुगृह्णन्ति। अतः तेभ्यः सर्वादौ स्वागतं व्याहरामः। पुष्पगुच्छप्रदानेन तेषां स्वागतं व्याहरन्तु इति अस्मत् कार्यशाला मुख्यसंयोजकान् आचार्यान् नारायणवैद्यवर्यान् सम्प्रार्थये। पुष्पगुच्छं प्रदाय आचार्याणां स्वागतं व्याहरन्तु इति। मुख्य अतिथयः अस्माभिः अद्य सम्प्रार्थिताः, ते च समवेताः सन्ति आचार्याः जनार्दन हेगडेवर्याः। तेभ्यः अपि स्वागतं व्याहरन्तु इति पुष्पगुच्छप्रदानेन स्वागतं व्याहरन्ति अस्माकं कार्यशालायाः मुख्यसंयोजकाः नारायणवैद्यवर्याः। येषां संयोजनं विना इयं कार्यशाला एव न प्रवर्तते। अत्र प्रधानभूतकारणरूपेण सन्ति अस्माकं शिक्षाशास्त्रिप्राध्यापकाः आचार्याः डॉक्टर नारायणवैद्यवर्याः। अतः तेभ्यः अपि समारोपसमारोहेऽस्मिन् स्वागतं व्याहरन्तु इति अस्माकं परिसरीय निदेशकवर्यान् आचार्यान् हंसधर झा महाभागान् सम्प्रार्थये। तेभ्यः पुष्पगुच्छप्रदानेन स्वागतं व्याहरन्तु इति। अस्याः कार्यशालायाः ज्ञानप्रवाहस्य महती परिपूर्णता कथं सञ्जायते इत्युक्तौ व्याख्यानेन, वैदुष्यपूर्णव्याख्यानेनैव एतादृशी कार्यशाला परिपूर्णतामीति। तत्र कारणीभूताः सन्ति प्राध्यापकाः अत्र आगत्य अस्मान् उद्बोधितवन्तः आचार्याः उमामहेश्वरवर्याः। तेऽपि अत्र समुपस्थिताः सन्ति। अतः तेभ्यः अपि पुष्पगुच्छप्रदानेन स्वागतं व्याहरन्तु इति आचार्यान् नारायणवैद्यवर्यान् सम्प्रार्थये। अभिभावकान् विना एषा कार्यशाला नैव समाप्यते, सफलतापि न भवति। अतः भागग्राहिणः एव अत्र प्रधानरूपाः भवन्ति। तेभ्यः अपि सर्वादौ स्वागतम् इदानीं व्याहरामि। सर्वेभ्यः स्वागतं सुस्वागतम्। एवमेव या कार्यशाला अत्र समायोज्यते सर्वत्रापि आगत्य तेन फलान्विताः भवन्तु इति सम्प्रार्थयामि। एवं तान्त्रिकसहायं विना अस्याः कार्यशालायाः प्रसारणं वा अस्याः कार्यशालायाः प्रचारो वा नैव भवितुमर्हति। तत्र अस्माकं कृते अत्यन्तम् उपकृतवन्तः अस्माकं सङ्गणकीयप्राध्यापकाः आचार्याः रवीशमहोदयाः। तेभ्यः अपि पुष्पगुच्छं प्रदाय स्वागतं व्याहरन्तु इति अस्माकं नारायणवैद्यवर्यान् सम्प्रार्थये। एवमेव अस्याः कार्यशालायाः कृते ये प्रत्यक्षरूपेण परोक्षरूपेण च साहाय्यं कृतवन्तः उपकृतवन्तः तेभ्यः सर्वेभ्योऽपि समारोपसमारोहेऽस्मिन् स्वागतं व्याहरामि। एकेनैव वचसा स्वागतं व्याहरामि।
सर्वेभ्यः सुस्वागतम्। अधुना अस्याः कार्यशालायाः प्रतिवेदनस्य अवसरः। अस्यां कार्यशालायां किं कृतं, कीदृशफलम् अस्याः कार्यशालायाः वर्तते, प्रयोजनं कीदृशमस्ति इति अस्माभिः अन्ते एव ज्ञातुं शक्यते। यतोहि यागस्य अनुष्ठानात् परमेव फलं जायते। अतः अन्तिमे घट्टे वयमिदानीं प्रतिवेदनस्य श्रवणं कुर्मः, येन वयं सर्वेपि कार्यशालायाः स्वरूपं तस्याः प्रयोजनं च ज्ञातुं शक्नुमः। अतः तदर्थं शिक्षाशास्त्री छात्रम् आयुष्मन्तं शशाङ्कम् आह्वयामि, कृपया प्रतिवेदनं श्रावयतु इति। नमस्सभायै सभापतिभ्यश्च। केन्द्रीय संस्कृत विश्वविद्यालयान्तर्गते कर्नाटकराज्यस्य चिक्मङ्गळूरु जिल्लायाः शृङ्गेरी तालूकस्य श्री राजीव गान्धी परिसरे आचार्याणां कुलपतिवर्याणां श्रीनिवास वरखेडी महाभागानां संरक्षणे किञ्च श्री राजीव गान्धी परिसरस्य हंसधर झा महाभागानां निदेशकानां मार्गदर्शने शिक्षाशास्त्र प्राध्यापकानाम् आचार्याणां डॉक्टर नारायण वैद्यवर्याणां संयोजने च दिनद्वयात्मिका लघुकथा लेखन वाचन कार्यशाला इति 25-द्विसहस्रतमवर्षस्य मार्च मासस्य 29 दिनाङ्के प्रारब्धा। अस्यां कार्यशालायां निर्विघ्नपरिसमाप्त्यर्थं शिक्षाशास्त्री प्रथमवर्षीय छात्राध्यापकेन विवेकानन्देन सरस्वती स्तवनपूर्वकं मङ्गलाचरणं कृतम्। ततः निदेशकैः आचार्यैः हंसधर झावर्यैः अतिथिरूपेण समागतैः डॉक्टर HR विश्वासवर्यैः तथैव डॉक्टर शान्तला विश्वासवर्याभिः च दीपप्रज्वालनपूर्वकं कार्यशालायाः उद्घाटनं कृतम्। ततः आचार्यैः डॉक्टर नारायण वैद्यवर्यैः स्वागतभाषणं कृतम्। ततः आचार्यैः निदेशकैः हंसधर झावर्यैः अध्यक्षभाषणं कृतम्। अन्ते च कार्यशालायाः सत्रस्य समापनं शान्तिमन्त्रपूर्वकम् अभवत्। ततः प्रथमसत्रस्य आरम्भः आचार्यैः विश्वासवर्यैः कुञ्चिका विश्वासवर्यैः कृतं। तत्र तैः कथालेखनविषये संवादात्मकरूपेण व्याख्यानं कृतं। सत्रेऽस्मिन् तैः मम्मटाचार्येण विरचितं काव्यप्रकाशग्रन्थमादाय उत्तमलेखनस्य निर्माणं कथं कर्तव्यम् इत्यस्मिन् विषये प्रतिपादितं। किञ्च उत्तमाः कथाः स्रष्टुम् अपेक्षितानाम् अंशानां विषयेपि व्याख्यानं कृतम्। द्वितीये सत्रे शान्तला विश्वासवर्याभिः संवादात्मकरूपेण छात्राणां गणशः विभागं कृत्वा तेषां कृते कथाः प्रदाय कथानां पूरणं कर्तुम् उक्तं। तेन माध्यमेन कथानाम् अभ्यासः सम्यक् रूपेण कारितः। ततः अपराह्ने ताभिः तथैव विविधाः कार्यकलापाः समायोजिताः, यत्र छात्राणां कृते कथालेखनस्य शैली ज्ञाता। प्रथमदिनस्य अन्तिमे सत्रे आचार्यविश्वासमहोदयैः कथायाः स्वरूपं कथं भवति इत्यस्मिन् विषये उक्तं। किञ्च वेतालकथा एका श्राविता, या च मनोहररूपा आसीत्। द्वितीयदिनस्य प्रथमे सत्रे आचार्यैः जनार्दन हेगडे वर्यैः संस्कृतत्वम् इत्यस्मिन् विषये प्रतिपादितं।
तत्र मातृभाषायाः प्रभावः व्यवहारे न्यूनीकर्तव्यः। भाषाद्वारा नियमाः ज्ञेयाः, तदनन्तरं व्याकरणद्वारा नियमाः ज्ञातुं शक्यन्ते इत्यस्मिन् विषये तैः प्रतिपादनं कृतम्। षष्ठे सत्रे कथासु वाचोयुक्तीनां प्रयोगविषये डॉक्टर उमामहेश्वरवर्यैः प्रतिपादितम्। तत्र लोकप्रसिद्धाः रामायणभारतादिमूलाः पुनश्च प्रतिज्ञागर्भिताः वाचोयुक्तयः कथं भवन्ति इत्यस्मिन् विषये तैः प्रतिपादितम्। सप्तमे सत्रे कथा संविधानम् इत्यधिकृत्य उमामहेश्वरवर्यैः प्रतिपादनं कृतं, यत्र च कथावाचनं शालासु क्रियन्ते चेत् कथं भवन्ति इत्यस्मिन् विषये उक्तं। किञ्च प्रत्यहम् आनन्दार्थं कथानां लेखनं कर्तव्यं, साभिप्रायविशेषणं शीर्षकेषु योजनीयम् इत्यादीन् विषयान् उत्तमान् ते प्रतिपादितवन्तः। अन्तिमे च सत्रे धर्मसूक्ष्माणां संक्रमणं कथामाध्यमेन शक्यते, किञ्च कथाप्रकाराणां विषये कथा किमर्थं लेखनीया, कथालेखनविषये अवधेयाः अंशाः, कथालेखने के विषयाः ज्ञेयाः इत्यादीन् विषयान् प्रस्तुतवन्तः आचार्याः जनार्दन हेगडे वर्याः। तदनन्तरं समापनसमारोहः आरब्धः, यत्र अध्यक्षपदम् अलङ्कृतवन्तः निदेशकवर्याः हंसधर जावर्याः, तथैव संयोजकरूपेण स्थानम् अलङ्कृतवन्तः आचार्याः नारायणवैद्यमहोदयाः, तथैव अभ्यागतरूपेण स्थानम् अलङ्कृतवन्तः आचार्याः जनार्दन हेगडे महोदयाः। सञ्चालकाः भूत्वा आचार्याः आदर्शभट्टमहोदयाः सुष्ठुरूपेण सञ्चालनं कृतवन्तः इत्युक्त्वा अहं विस्तरात् विरमामि। धन्यवादः। एतादृशप्रतिवेदनस्य श्रवणेनैव वयम् अवगन्तुं शक्नुमः यदुद्दिश्य इयं कार्यशाला प्रवृत्ता सा कार्यशाला सफला सञ्जाता इति वयं ज्ञातुं शक्नुमः। अतः प्रतिवेदनं श्रावितवते आयुष्मते शशाङ्काय साधुवादाः। वयं स्वतः प्रामाण्यवादिनः, प्रामाण्यं प्रत्यक्षादिकं, तत्र अनुभवः एव ज्ञानं। ज्ञानं द्विविधं, तत्र स्मृतिभिन्नं ज्ञानम् अनुभवः, स च अनुभवः पुनः द्विविधः, यथार्थानुभवः अयथार्थानुभवश्चेति। अतः यद्यपि प्रतिवेदनश्रवणेनैव वयम् अवगन्तुं शक्नुमः, अथापि भागग्राहिणां कीदृशः अनुभवः अत्र सम्प्राप्तः इति ज्ञातुम् अनुभवस्य कथनं कर्तुम् अहम् आयुष्मन्तं राघवमिश्रम् आह्वयामि। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। श्रीगुरुभ्यो नमः। श्री राजीव गांधी परिसरे दिनद्वयव्यापिन्याः कार्यशालायाः समापनसत्रे वयं वर्तामहे। अस्याः कार्यशालायाः विषयः लघुकथालेखनं वाचनञ्च इति आसीत्। भवन्तः सर्वे जानन्ति एव। अत्र व्याख्यानं कर्तुम् अखिल भारतीय शिक्षण प्रमुख डॉक्टर HR विश्वासवर्याः समागताः। एते कथालेखनं तथा च कथालेखने कल्पना विकासः इति विषयं द्वयं स्वीकृत्य व्याख्यानं कृतम्। तत्र ते उक्तवन्तः कथालेखनार्थं कल्पना कर्तव्या, तथा च अन्या कथालेखनात् पूर्वं बह्व्यः कथां पठनीया। एवमेव डॉक्टर शान्तला विश्वासवर्या आचार्या कथालेखने भाषा शुद्धता, कथालेखने
कल्पनाविकासार्थम् अभ्यासः इति विषयद्वयं स्वीकृत्य व्याख्यानं कृतम्। एवमेव डॉक्टर जनार्दन हेगड़े वर्या डॉक्टर एन उमामेश्वर वर्याः च स्ववचोभिः अस्मान् लघुकथालेखनाय पाठितवन्तौ। अत्र डॉक्टर शांतला विश्वासवर्या व्याख्यानावसरे एका लघुकथालेखन क्रीडा आयोजिता। अत्र यः समीचीना कथा लेखिष्यति तस्य कृते पुरस्कार व्यवस्था कल्पिता। तस्मात् कारणात् छात्राणां कथालेखने प्रवृत्ति जाता। अहमपि कथात्रयं लिखितवान्। पुरस्कारं तु न प्राप्तम्। इयं कार्यशाला येन उद्देश्येन परिकल्पिता तत् उद्देश्यं सफलं भविष्यति इति अहं विश्वसिमि। अद्य आरभ्य वयं कृषिं करिष्यामः इति उक्त्वा विरमामि। धन्यवादाः। अनुभवकथनं कृतवते आयुष्मते राघवमिश्राय साधुवादाः। अधुना आयुष्मती ऋषिता स्वकीयाम् अनुभवं प्रकटयति। ओम वीतरागाय नमः। नमः सभायै साध्यक्षाय सर्वान् अभिवादये। व्याकरणे एकः न्यायः भवति। क्विप प्रत्ययस्य विषये अहं पठितवती यत् चंपः पुष्पं खण्डोऽपि न जायते। यदि वयं चंपा पुष्पं शतदा विभाजयामश्चेदपि तस्य सुगन्धः तु भवति एव। भवतु नाम एषा दिनद्वय व्यापिनी कार्यशाला सभा परिसमाप्तिम् इति, तथापि अस्य प्रभावः अस्माकं जीवने आजीवनं जीवनपर्यन्तं भविष्यति इति निर्णयः कुर्मः वयम्। अहं स्वात्मनि वदामि यत् यदा अहं संस्कृतक्षेत्रे प्रविष्टा तदानीम् अहं किमपि पुस्तकं स्पृशामि चेत् एकं त्यक्त्वा द्वितीयं यदि स्पृशामि चेत् तदुपरि नामः तु महोदयानामेव वर्तते। ततः मयि बहु तीव्रा इच्छा जाता यत् एकदा महोदयैः द्रष्टव्यः इति, एकदा महोदयं पश्यामि इति दिदीक्षे इति इच्छा जाता। एवं अद्य सा इच्छा पूर्तिम् एति इति एवं वयं ग्रन्थेषु बहु प्रयत्नं कृत्वा अन्विष्यामः किं वाचोक्ति इत्यादि न्यायः, परन्तु एकस्मिन् एव कालांशे तत्सर्वम् अस्माकं कृते दत्तवद्भ्यो आचार्येभ्यो शततः धन्यवादान् वितरामि। एवम् आचार्यैः उक्तं यत् वयं सर्वे काव्यक्षेत्रस्य कृषकाः इति। वृष्टि भवतु न वा एषा तु भिन्ना कथा, परन्तु वयं तु श्रद्धानः भूत्वा कार्यं कुर्मः इति विश्वासः इति निर्णयं करोमि। अहम् अस्मात् बहु मुदिता इति एवं सर्वेभ्यो धन्यवादः वितनोमि। कार्यशालायाः समाप्तिः भवति, परन्तु ज्ञानप्रवाहस्य समाप्तिरेव न भवति इति यथार्थानुभवं प्रकटितम् इति संभावयामि। अतः आयुष्मती ऋषितायै साधुवादाः। अधुना अभ्यागतभाषणम्। इमे आचार्याः देशविदेशेषु प्रथितयशसः महर्षि नारदः इति बिरुदेन च सम्मानिताः। एवमेव राष्ट्रपतिपुरस्कारेण च सभाजिताः सन्ति। अस्माकं सौभाग्यवशात् अद्य यद्यपि युगादिपर्व वर्तते, अथापि अस्माकं सौभाग्यवशात् बहुदूरात् अत्र समायाताः सन्ति अस्मान् उद्बोधयितुम्। अद्य प्रातः एते अस्मान् व्याख्यानेन वैदुष्यपूर्णेन उद्बोधिताः, परन्तु इदानीमपि अस्माकं सौभाग्यवशात् अत्र सम्प्रार्थिताः समवेताश्च सन्ति। अतः तान् आचार्यान् डॉक्टर जनार्दन हेगडेवर्यान् सम्प्रार्थये कृपया स्ववचोभिः अस्मान् अनुगृह्णन्तु इति।
नमस्सभायै ज्येष्ठेभ्यश्च। साहित्यम् अधिकृत्य गते वर्षे अस्मिन् वर्षे वर्षद्वयावधिकं कालं दिनद्वयेन वयम् उपसंगृह्य चर्चां कृतवन्तः। क्रोधसंवत्सरे विश्वावसुसंवत्सरे वर्षद्वये वयं चर्चां प्रवर्तितवन्तः। साहित्य सृष्टिविषये अवधातव्याः द्वित्राः अंशाः इतोपि सन्ति इति भासते। एकः अंशः भारतीयता। अद्य या साहित्यसृष्टिः प्रचलति तत्र ख्यातनामानः ये सन्ति ते सर्वेपि आधिक्येन पाश्चात्यदृष्टिवन्तः। प्रसिद्धाः लेखकाः, चलच्चित्रनिर्मातारः, पत्रिकासु स्तम्भलेखकाः एतादृशाः सर्वेपि आधिक्येन पाश्चात्यदृष्टिवन्तः। कदाचित् अहमेव आश्चर्येण स्तब्धः। येषु मासेषु काचित् वार्ता पठिता, विदेशीय संस्था धनबलेन, विशिष्य अमेरिका सर्वकारः प्रभूतं धनमस्ति, अस्माकं देशस्य भविष्यमेव परिवर्तयितुम् एतान् पत्रकारान्, सम्पादकान् धनदानेन, पुरस्कारादिदानेन क्रीत्वा 700 जनान्, प्रमुखान्, ख्यातनामानः प्रभावेन तेभ्य उद्योगं ददाति, प्रशस्तिं ददाति, फेलोशिप् ददाति, किमपि कृत्वा 700 ख्यातनामानः भारते विद्यमानाः तेभ्यः धनं दत्वा अस्माकं भारतस्य राजनीतौ अस्थिरतां सम्पाद्य देशस्य अधोगतिं कल्पयितुं प्रयतमानः आसीत्। इदं कदा ज्ञातं? तत्र यदा निर्वाचनं जातं तदानीं यः नायकत्वम् ऊढवान् स एव प्रकाशितवान्, इतः पूर्वं ये आसन् ते एतादृशं कृतवन्तः, मम शासनकाले एतद् न भविष्यति इति। प्रपञ्चः कुत्र अस्ति, कथं गच्छति, वयम् अवगन्तुमेव न शक्नुमः। अस्माकं देशमेव ते क्रीणन्तः सन्ति। तावत् धनं तेषाम् अस्ति। अतः साहित्यसृष्टिः केवलं साहित्यमात्रं नास्ति, भारतीयतामेव क्रेतुं ते सज्जाः सन्ति विदेशीयाः। ये भारते सन्ति ते आत्मानं न विक्रीतवन्तः, तथापि ख्यातनामाः आधिक्येन वामवादिनः। कथां पश्यन्तु, चलनचित्रं पश्यन्तु, इदानीम् अवार् आगतं, सन्देहं विना वक्तुं शक्नुमः इदं वामवादिनां चित्रमस्ति। समाजे कश्चन दोषः इदानीमपि स्यात्, पूर्वमपि आसीत्, तादृशं दोषं पर्वतीकृत्य दर्शयित्वा एते चलनचित्रं निर्मान्ति, कथाः लिखन्ति, उपन्यासान् लिखन्ति। उद्देशः कः? समाजे विघटनम् उत्पादनीयम्। अस्माकं देशे विघटनम् उत्पादयितुं तत्त्वानि बहूनि सन्ति। देशस्य ऐक्यं सम्पादयितुं तत्त्वानि अल्पानि सन्ति। तर्हि देशस्य विघटनं, मतिभेदः, परस्परकलहः। इदानीं द्विभाषानीतिः, त्रिभाषानीतिः इति एका चर्चा दक्षिणभारते प्राधान्येन प्रचलति। उद्देशः कः? प्रादेशिकता यदि अधिका भवति तर्हि देशस्य ऐक्यं कथं भवेत्? अहं मम गृहमात्रं चिन्तयामि तर्हि अन्येषां गृहाणां विषये का चिन्तयेत्? मम गृहे विद्यमानम् अवकरम् अहं मार्गे क्षिप्तवान्, तर्हि किं सिद्धं? मम गृहं स्वच्छं जातं, किन्तु मार्गः स्वच्छः जातः, मार्गविषये का चिन्तयेत्? सर्वैः सम्भूय चिन्तनीयं। केवलं मम गृहमात्रं चिन्तयामि, अन्येषां गृहं न चिन्तयामि इति एकं राज्यं वदति। अन्यराज्यं वदति वयं यत् करं दत्तवन्तः केन्द्रसर्वकाराय तत्र एतावान् भागः अस्माभिः प्राप्तव्यः। कस्मै दत्तमिदं? भारताय दत्तं।
सर्वेषु देशेषु देशे समानता नास्ति। केचन सम्पत्तियुक्ताः सन्ति, केचन दौर्बल्ययुक्ताः सन्ति। इदानीं भवान् करं यावत् दत्तवान् तस्य एतावान् भागः दातव्यः, तर्हि यः कष्टस्थितौ अस्ति तस्य साहाय्यार्थं धनं कुतः प्राप्येत? स्वहितमात्रं चिन्तयामः, अन्येषां हितं, देशस्य हितं, समाजस्य हितं न चिन्तयामः। एतादृशम् अद्यत्वे आधिक्येन प्रचलति। अत एव वयं यदि आकस्मिकरूपेण साहित्यसृष्टौ प्रवृत्ता भवेम तर्हि एषा दृष्टिः मनसि आकस्मिकरूपेण इत्यस्य उद्देशः कः? तथा प्रयत्नं कुर्याम वा न वा इति अहं तु न जानामि। यदि प्रयत्नं कुर्याम तर्हि भारतीयता स्थापनीया। कस्मिन् अंशे भारतीयता राहित्यं भवति, कस्मिन् अंशे भारतीयता साहित्यं भवति इत्येव नावगम्यते। विशिष्य अनुवादम्, अहमपि अनुवादं बहुधा करोमि, कथां चिनोमि, कथा रोचते, किन्तु तत्र अन्ततो गत्वा पश्यामि एतस्य सन्देशः भारतीयता विरुद्धः अस्ति। तर्हि तां कथाम् अहम् उत्तमकथा मह्यम् अरोचत, किन्तु किं करोमि, तत्त्वं यदस्ति तद् भारतीयता विरुद्धमस्ति, तर्हि तादृशकथायाः अनुवादम् अहं कर्तुं न शक्नोमि। एवं रचना न कुर्यामि। यदि अन्ये कुर्वन्ति तर्हि अहमपि करोमि। तर्हि भारतीयता संरक्षणं कैः करणीयम्? अतः अयम् अंशः यदि साहित्यं सृज्येत तर्हि मनसि स्थापनीयः। इदानीम् एका कथा अस्माभिः सर्वैः ज्ञायते, काकशृगालयोः कथा। काकः उपरि रोटिकां मुखेन गृहीतवान्, शृगालः तस्य स्तुतिं करोति, एवञ्च शृगालः तत् काकस्य रोटिकां प्राप्तवान् अथवा प्राप्तुमिच्छति, एषा कथा। तस्य शिरोनाम भवति शृगालस्य बुद्धिमत्ता। अहमपि बाल्ये तदेव पठितवान्। वञ्चकः यः अस्ति सः इदानीं काकं वञ्चयन् अस्ति। शृगालः बुद्धिमान् वा वञ्चको वा सः? हा, वञ्चकः शृगालः इति लेखनीयमासीत्, किन्तु अहम् आबाल्यात् पठितवान् बुद्धिमान् शृगालः, तन् वञ्चना नाम बुद्धिमत्ता। एतत् मया एव बाल्ये पठितम्। अहमपि गीतरूपेण आसीत्, कण्ठस्थीकृतवान्, बुद्धिमान् शृगालः इत्येव अहमपि पठितवान्। अनन्तरं विवेकं प्राप्नोमि, अरे वञ्चनामेव बुद्धिमत्तां मां वदन्ति किल, इदं कियता प्रमाणेन योग्यं भवितुमर्हति। तर्हि अस्माभिः तन्नाम कथम् अस्मासु भेदभावं जनयन्ति, अस्माकं मतिं कथं कलुषयन्ति, एतद् द्रष्टव्यम्। इदानीमपि शिक्षितसमाजः, शिक्षावान् समाजः यः अस्ति, कथं भावः उत्पाद्यते, भवतां पितरः मूर्खाः, मातापितरौ मूर्खौ, यथा तौ कृषिं कृतवन्तु। यः कृषिम् अकृत्वा वैट् कालर् जाब् इति तत्सर्वं करोति सः श्रेष्ठः। यः समाजं वञ्चयति सः श्रेष्ठः। यः चित्रनटः नैतिकता एव नास्ति सः श्रेष्ठः। यः क्रीडापटु धनार्थं क्रीडति सः श्रेष्ठः। अयं सन्देशः अद्य समाजस्य पुरतः अस्ति। एतं सन्देशं निवारयितुं तु वयं न शक्नुमः, किन्तु अस्माभिः कथादिद्वारा, बालकथा स्यात्, लघुकथा स्यात्, उपन्यासकं स्यात्, कीदृशः सन्देशः देयः, कीदृशः सन्देशः समाजस्य पुरतः उपस्थापनीयः इति विषये अस्माकं विवेकः स्यात् इति चिन्तयामि। अतः कथालेखनसमये एते अंशाः, विशिष्य भारतीयता, कापि कथा यदि भवति तर्हि समाजस्य लोपम् उद्धृत्य काचित् कथा भवति, सा मम दृष्ट्या श्रेष्ठा कथा न। तस्य प्रशस्तिः तया कथया प्रशस्तिः प्राप्ता स्यात्, ख्यातिः प्राप्ता स्यात्, किन्तु सा श्रेष्ठा कथा न। किन्तु एतादृशकथानां लेखनं प्रवृत्तिः संस्कृतक्षेत्रे दृश्यते। अत्र चलनचित्राणि, संस्कृतक्षेत्रे चलनचित्राणि बहु न्यूनानि। केरलस्य कश्चित् एकं चलनचित्रं निर्मितवान्। तत् अहम् अन्तं न पठितवान्, न श्रुतवान्, मम तत्र दर्शने आसक्तिर्न जाता। चलनचित्रस्य ख्यातिः जाता, अन्येपि प्रशंसां कृतवन्तः। किमर्थं प्रशंसा कृता इत्युक्ते केरले काचित् परम्परा पूर्वमासीत्, इदानीं नास्ति सा। तन्नाम एकां ज्येष्ठः पत्नी परिणयति,
तस्याः एव उपयोगम् अन्ये गृहजनाः कुर्वन्ति इति काचित् परम्परा पूर्वमासीत्। इदानीं सा परम्परा केरलेष्वपि नास्ति। तादृशीम् एकां मृतां परम्परां सः प्रदर्श्य प्रशस्तिं प्राप्तवान्। संस्कृतचलनचित्रं केरलीयः जनः तमिळ्नाडु मध्ये उद्योगं कुर्वन् एतादृशं कृतवान्, प्रशस्तिः प्राप्ता। तस्य प्रशस्तिः केन दत्ता स्यात्, अद्यत्वे प्रशस्तिस्तु विक्रीयते, अतः प्रशस्तिः प्राप्ता इत्यस्य बहु वैशिष्ट्यं नास्ति, तथापि ख्यातिः आसीत्। किन्तु चलनचित्रस्य सन्देशः एतादृशः, समाजे कश्चन दोषः भवति, तं दोषं पर्वतीकृत्य एते ख्यापयन्ति, एतस्मात् समाजस्य हानिर्भवति। अतः अस्माभिः यदि कथा लिख्येत एषा दृष्टिः न स्थापनीया। तथैव भाषाविषये द्वित्रानंशानां पूर्वकालांशे उक्तवान्। इदानीं नूतनशब्दाः स्रष्टव्याः, इदानीम् एतत् साधनमस्ति, एतदस्ति, एतेषां निमित्तं शब्दाः आवश्यकाः। एतेषां विषये अस्माकं का दृष्टिः भवेत्? इदानीं केषाञ्चित् शब्दानां यथास्थितं प्रयोगः क्रियते। राबर्ट् इति कश्चन अस्ति, राबर्टस्य इति प्रयोगः क्रियते। अयं प्रयोगः साधुः। प्रोफेसर् अस्ति, प्रोफेसरस्य इति प्रयोगः असाधुः। तर्हि राबर्टस्य इत्यस्य प्रोफेसरस्य इत्यस्य कः भेदः? एतादृशाः अंशाः, तदा भाषागताः केचन अंशाः सन्ति, तेपि अस्माभिः अवगन्तव्याः सन्ति। एते व्याकरणे चर्चिताः सन्ति, किन्तु सूत्रैः विवृताः न, किञ्चित् प्रमाणेन विवृताः स्युः। व्यवहारे कथं करणीयमिति कथालेखनसमये एतादृशाः बहवः अंशाः मनसि स्थापनीयाः। अतः विशिष्य कथालेखन कृषिः आधिक्येन प्रयत्नार्थम् अभ्यासार्थं कथालेखनस्य प्रवृत्तिः दर्शनीया। किन्तु यथा पूर्वतनकालांशे अहम् उक्तवान् तथा प्रकाशनार्थं लेखनं श्वः पत्रिकायाम् अथवा वाट्सप् मध्ये प्रकाशितं भवेत् इति, तथा त्वरा अद्य उत्पत्तिः श्वः एव तस्य फलं प्राप्येत इति त्वरा इति मास्तु। सावधानतया कथां लिखामः, अभ्यासं कुर्मः, तादृशप्रवृत्तिः अस्माभिः दर्शनीया। कथायां या भाषा भवति सा तु सरलमानकसंस्कृतेन भवेत् इत्यत्र मम नैर्भर्यमस्ति। कारणद्वयेन, एकं तु शुद्धता। वयं प्रौढसंस्कृतम् अवलम्बितुं प्रयासं करिष्यामः, किन्तु अस्माकं ज्ञानं सर्वत्र भवति इति नास्ति। कः धातु परस्मैपदी, कः धातु आत्मनेपदी, कः लकारे कस्मिन् लकारे किं रूपमिति वयं सम्यक् यदि न जानीयामः, प्रयोक्तुं प्रयासं करिष्यामः, तर्हि अशुद्धयः बहुधा भवन्ति। अतः शब्दस्वरूपं ज्ञात्वा सरलमानकसंस्कृतेन लेखनम् अस्मान् संरक्षति। मम तु पूर्णः अनुभवः अस्ति। सरलमानकसंस्कृतमेव मम भाषाशुद्धतायाः कारणम्। भाषाशुद्धता विषये किञ्चित् अहम् एकं लघु अनुभवं वक्तुम् इच्छामि। अत्रैव सन्निधानस्य विषये अस्माकं सर्वेषां परिचयः स्यात्। महास्वामिनः इति वा कोऽपि शब्दः उच्यते, महासन्निधानं। ते तु षट्शास्त्रपण्डिताः। आधिक्येन आध्यात्मिक एतद् कथापुस्तकम् इत्यादिषु पठनप्रवृत्तिः तेषां न भवति। एतत् वयं जानीमः, यतोहि तेषां जीवनं सर्वमपि वयं जानीमः। शास्त्रग्रन्थाः अध्ययनम्, अध्यापनं, चिन्तनम् एतदेव, अन्यत् सर्वम् आध्यात्मिकव्यवहाराः सन्ति। ते मम कथापुस्तकम् अहं कदाचित् अन्यपुस्तकानि यदा प्रेषयामि तदपि कथापुस्तकं तस्मै महास्वामिवर्याय प्रेषितवान् आसम्। ते तत् पुस्तकं कथापुस्तकं तत् आन्तं पठितवन्तः सन्ति। पठित्वा तत्र यत्र यत्र मुद्रणदोषाः, भाषागतदोषाः सन्ति सर्वमपि हस्ताक्षरैः परिष्कृतवन्तः सन्ति। एकैकम् अक्षरं न पठितवन्तः, एवं पठन्ति, अत्र पुटद्वयमस्ति यत् पठितवन्तः, पुनः किञ्चित् अग्रे गच्छन्ति अत्र पठन्ति, पुनः किञ्चित् अग्रे गच्छन्ति अत्र पठन्ति, एवं कृत्वा ते पठितवन्तः। कथादृष्ट्या न भाषादृष्ट्या एकं पुस्तकं परिष्कृतवन्तः। अनन्तरं कञ्चित् शिष्यं ते उक्तवन्तः, एतत् पुस्तकं मया परिशीलितम्, एते अत्र दोषाः सन्ति, अतः तं लेखकं कदाचित् प्रीत्या भवान् स्मारयतु, दोषदृष्ट्या न
किन्तु परिष्कारः भवतु इति उद्देशेन उक्तमस्ति इति उक्तवन्तः। प्रथमा घटना, ते किमर्थं तत् कथापुस्तकं पठितवन्तः स्युः? शिष्यप्रीतिः। ते एकं वचनम् उक्तवन्तः, अन्यं कञ्चित् वदेयं चेत् सः मम कथापुस्तके दोषाः सन्ति इति एते श्रीचरणाः दोषम् उद्भावयन्ति इति कुपिता भवेयुः। जनार्दनः तथा न कुर्यात् इति मम विश्वासः अस्ति, तस्मात् तम् एतं विषयं वदतु इति प्रथमानुभवः। अनन्तरकाले प्रायः वर्षानन्तरं पुनः एकं कथापुस्तकम् अन्यपुस्तके सह व्याकरणपुस्तके सह प्रेषितवान्। तदपि स्वीयैः अक्षरैः तत्र इदं कृत्वा परिष्कृत्य पुनः तान्येव वचनानि उक्त्वा ते पुस्तकद्वयं कथापुस्तकद्वयं यत्र श्रीचरणानां कथापुस्तकस्य न कोऽपि सम्बन्धः, विषयोऽपि लौकिकविषयः। यदि एवं पश्यामि श्रीचरणैः पठनीयं नास्ति, किन्तु तथा पठितवन्तः, अङ्कनमपि कृत्वा प्रेषितवन्तः। तत् पुस्तकम् इदानीमपि मम हस्ते अस्ति। किमर्थम् अमूल्यकामि? श्रीचरणाः किमर्थं दृष्टवन्तः स्युः? भाषाविषये आस्था अस्ति इति एकः तरम् अस्मिन् जने अयं जनः भाषाविषये आस्थां दर्शयति इति प्रथमः अंशः स्यात्। द्वितीयं, यदि अहं किं वदेयं सः सौहार्दभावेन स्वीकरोति इति स्यात्। अन्यथा तु श्रीचरणैः कथापुस्तकं पठनीयं नास्ति। तत्रापि अहं कश्चन सामान्यः जनः मम कथापुस्तकं श्रीचरणः किमर्थं पठेत्? एतस्य मूलं कारणम् अहं वदामि, सरलमानकसंस्कृतेन अहं यद् लिखितवान्, ते सरलमानकसंस्कृतस्य प्रतिपादकाः न, ते वदन्ति प्रौढसंस्कृतेनैव इति। किन्तु सरलमानकसंस्कृतविषये प्रीतिरस्ति, ततः एव शुद्धता अपि आगच्छति। अतः सरलमानकसंस्कृतम् अवलम्ब्य अस्माभिः व्यवहारः करणीयः। अन्यदेकम्, अयं परिसरः संस्कृतमयः भवतु इति अपेक्षा अस्ति। अस्माकं व्यवहारः संस्कृतेतरभाषया यावत् प्रचलेत् तावत् अस्य परिसरस्य गौरवं न वर्धिष्यति। अहम् एतेन सह कन्नडभाषया व्यवहारं करोमि, तस्य किमपि कारणं स्यात्, अयं मम ग्रामीणः इति कारणं स्यात्, किमपि कारणं स्यात्, सोऽपि संस्कृतं जानाति, अहमपि संस्कृतं जानामि, आवां द्वौ अपि अन्या भाषया व्यवहरन्तौ अस्माकं परिसरस्य गौरवं न्यूनीकुर्मः। एतद् अस्मासु अयं भावः अस्मासु स्थिरः भवतु। तत्र कदाचित् किं भवति, अन्यं दृष्ट्वा वयं व्यवहारं कुर्मः। मम शिक्षकः कन्नडभाषया वदति, तर्हि मया किमर्थं संस्कृतेन वक्तव्यम्? अयं प्रश्नः भवति। अथवा अन्ये संस्कृतेन न वदन्ति, अन्यान् दृष्ट्वा मया किमर्थं संस्कृतव्यवहारः परित्यक्तव्यः? सः कयाचित् भाषया वदतु, सः पापं करोति, मयापि पापं करणीयं वा? अहं तु पुण्यं सम्पादयामि, अहम् अस्माकं परिसरस्य गौरवं वर्धयितुम् इच्छामि। अतः सः कया भाषया वदति, सः कया भाषया वदति, सः कथं व्यवहारं करोति इति दृष्ट्वा अहं किमर्थं व्यवहारं करोमि? अहं राजीवगान्धी परिसरस्य छात्रः अस्मि, अस्य परिसरस्य गौरवं वर्धनीयं। वैदुष्यमात्रेण गौरवं न वर्धते। राजीवगान्धी परिसरस्य वैदुष्यमस्ति, तस्मात् गौरवमस्ति, किन्तु अन्यभाषया व्यवहारः इति यदस्ति तत् अत्यल्पप्रमाणेन भवेत्, तथा प्रयासः करणीयः। तद् अस्याः कार्यशालायाश्च एतस्य सम्बन्धः कोऽपि नास्ति, तत् अस्माकं कर्तव्येषु अन्तर्भवति। अतः तत् कर्तव्यं वयं सर्वे अनुसरेम इत्युक्त्वा सर्वेभ्यः धन्यवादान् समर्प्य विरमामि। धन्यवादः। कथायाः माहात्म्यं प्रतिपादयन्तः इमे आचार्याः संस्कृतभारत्याः सम्भाषणसन्देशस्य सम्पादकाः अस्माकं कृते सन्देशं प्रदत्तवन्तः। अस्माभिः संस्कृतेनैव व्यवहारः कर्तव्यः। एवमेव कथायाः तत्त्वविषये भारतीयतापि अस्माकं मनसि धार्या इति सन्देशं दत्तवन्तः। अतः आचार्येभ्यः डॉक्टर जनार्दन हेगडे वर्येभ्यः पुनरेकवारं धन्यताभावं वयं प्रकटयामः। करताडनेन धन्यताभावं प्रकटयामः। अधुना
आध्यक्षभाषणम् अतः अस्माकं परिसरस्य निदेशकान् आचार्यान् हंसधरझा महाभागान् सम्प्रार्थये कृपया आध्यक्षभणित्या अस्मान् अनुगृह्णन्तु इति। ॐ यं शैवासमुपासते शिवेति ब्रह्मेति वेदान्तिनो बौद्धा बोधेते प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैनशासनरता कर्मेति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम। मान्यमान्याः अस्यां सभायाम् अस्मिन् कार्यक्रमे समवेताः अस्माकं समादरणीयाः आचार्याः जनार्दन हेगड़े महाभागाः तथा च अस्माकं मध्ये समागताः अस्माकं सुहृदः उमामहेश्वर महोदयाः, कार्यक्रमस्यास्य संयोजकाः डॉक्टर वैद्य महोदयाः, संचालकाः डॉक्टर आदर्श महोदयाः, अन्येपि अस्माकं विद्वान् मित्राणि, प्रियांसः छात्राः छात्र्याः तथा च आचार्याः रविजी महोदयाः। वस्तुतः कार्यशालेयम् अत्यन्तं सफला इति मन्ये। श्रुतं मया अस्माकं छात्रपक्षतः अपि तेषाम् अनुभवकथनं श्रुतम्। अत्यन्तं समुचिता कार्यशाला आसीत् इति ज्ञायते। तेषाम् आगमनं तेषाम् उद्बोधनं छात्राणां कृते उपकाराय आसीत् इत्यपि स्पष्टं। विशिष्य इदानीम् अस्माकं मध्ये विराजमानाः सन्ति मुख्यातिथयः सम्मान्याः हेगड़े महोदयाः। तेषां भावः अपि इदानीम् अस्माभिः श्रुतः। कथं राष्ट्र हितकर भावः स्यात् अस्माकं हृदि, तदनुसृत्य एव अस्माकं अध्ययनं भवेत्, मननं चिन्तनं भवेत्, लेखनं भवेत्, सर्वमपि राष्ट्रहिताय स्यात्। एतादृशी भावना एतेषां हृदि विद्यते, अत्यन्तम् अनुकरणीया विद्यते भावना। अस्माभिः अपि तथैव चिन्तनीयं, तथैव व्यवहारः अपि कर्तव्यः। लेखनद्वारा, उपस्थापनद्वारा, उद्बोधनद्वारा। अतः एतेषां कृते अस्मत् परिसरपक्षतः यतोहि अत्यन्तं व्यस्ताः भवन्ति, एतेषां यशः समग्रेपि विश्वे विश्रुतं विद्यते। किन्तु अत्रत्यं सौभाग्यम् अस्माकं छात्राणां सौभाग्यमस्ति। एवं भूतानां विदुषां संस्कृतपुरुषाणां संस्कृताय समर्पित जीवनानाम् अत्र आगमनं सहजतया भवति इति शृंगेरी परिसरस्य भाग्यमस्ति, अस्माकं छात्राणां भाग्यमस्ति। अतः एकवारं परिसरपक्षतः श्रीमताम् अभिवादनं हृदयेन अभिवन्दनं कुर्मः।
अस्माकं प्राध्यापकाः अपि अत्यन्तं परिश्रम्य बहुविधकार्यक्रमाणाम् आयोजनं कुर्वन्ति, सम्पादयन्ति, हृदयेन परिश्रमं कृत्वा छात्राणां हिताय बहु किमपि कल्पयन्ति। अतः एते अपि नूनमेव अभिनन्दनीयाः सन्ति। विशिष्य अस्माकं कुशीलवाः अपि तद्वदेव सन्ति। वस्तुतः श्रद्धया एते सर्वत्रैव भागं गृह्णन्ति, तेषां लाभः अपि एभिः प्राप्यत एव। अतः एवमेव एते शास्त्रे दत्तचित्ताः भवन्तु, तत्सम्बन्धि कर्मसु सर्वे अपि मनोयोगेन कार्यं कुर्वन्तः सन्तु इत्येव तत्र मनसि कामनां निधाय छात्राणां कृते, सर्वेषां कृते, छात्रीणां कृते आशीर्वादम् अपि प्रयच्छामि, अभिनन्दनं च करोमि। धन्यवादाः। आशीर्वचोभिः संयुतेन आध्यक्षवचसा अस्मान् अनुगृहीतवद्भ्यः आचार्येभ्यः निदेशकवर्येभ्यः हंसधरझावर्येभ्यः धन्यवादान् वयं करताडनेन समर्पयामः। मनुष्यस्य अत्यन्तं प्रधानभूतः भावः अस्ति धन्यताभावः। अयं नास्ति चेत् मनुष्यः एव अपरिपूर्णः भवति। अतः कार्यक्रमस्यास्य ये परिश्रमं कृतवन्तः कार्यक्रमस्य कृते, कार्यशालायाः कृते, तेभ्यः सर्वेभ्योऽपि धन्यवादान् समर्पयन्तु इति अस्माकं कार्यशालायाः मुख्यसंयोजकवर्यान् आचार्यान् डॉक्टर नारायणवैद्यवर्यान् सम्प्रार्थये। नमो विद्यागणपतये, नमः शङ्करशारदाभ्यां। मान्याः अद्यतनसभायाः अध्यक्षाः, अस्माकं परिसरस्य निदेशकाः आचार्य हंसधर झा महोदयाः, मुख्य अभ्यागताः ऋषितुल्याः डॉक्टर जनार्दन हेगडे महोदयाः, एवम् अत्र उपस्थिताः भागग्राहिणः, अन्ये च अस्य परिसरस्य अध्यापकाः। मम कार्यं तु वस्तुतः धन्यवादार्पणम् एव अस्ति, अथापि वाक्यद्वयम् उक्त्वा अग्रे धन्यवादार्पणम् अहं करिष्यामि। अस्माकं विश्वविद्यालयस्य प्रधानम् उद्देश्यं भवति छात्राः अध्यापकाश्च अध्ययनशीलाः स्युः। यो नो चानस्सनो महान् इति ध्येयम् आश्रित्य अस्माकं विश्वविद्यालयः प्रवर्तते। अस्माकं विश्वविद्यालयः न केवलं भारते अपि तु अन्ताराष्ट्रियस्तरे राजते। अनेके कार्यक्रमाः अस्माकं विश्वविद्यालयेन सञ्चाल्यन्ते। एतेन एव अस्माकं विश्वविद्यालयस्य प्रतिष्ठा वर्धते। न केवलम् एतादृशकार्यक्रमाणाम् आयोजनेन प्रतिष्ठा वर्धते, अपि तु अस्माकं परिसरेषु अधीयानानां छात्राणां यदा गुणस्तरः प्रवर्धते तदानीम् अस्माकं विश्वविद्यालयस्य विकासः जातः इति सर्वत्र देशे ज्ञातुम् अर्हन्ति। एवम् अस्माकं अभ्यागतानां जनार्दन हेगडे वर्याणां खेदः आसीत्। प्रातः एभिः स च खेदः आदौ प्रकटितः। स्थाने अहं व्याख्यानं करोमि वा इति तेषां कश्चन खेदः आसीत्। स्थाने भवद्भिः व्याख्यानं न कृतं काचित् उक्तिः अस्ति अथवा व्यवहारः अस्माकं लोके दृश्यते। सागरं गन्तुकामः हिमः मन्दं मन्दं गच्छति, किन्तु सागरं गच्छति। तथा एव अस्माकं परिसरीयाः छात्राः भवद्भिः अध्यापिताः इमे सर्वेपि छात्राः अवश्यं कथालेखनं करिष्यन्ति। तत्रापि विशिष्य संस्कृतक्षेत्रे विशिष्टाः कथाः एते लेखिष्यन्ति। आङ्ग्लभाषायां प्रसिद्धि अस्ति वैट् टैगर् इति ग्रन्थः बहुभिः पठितः स्यात्। अरविन्द अडिग महोदयेन लिखितः स च ग्रन्थः मैन् बूकर् इत्याख्येन पुरस्कारेण सम्मानितः अस्ति। तादृश कथा लेखन ग्रन्थान् इमे लेखितुं समर्थाः अग्रे भवेयुः।
तथा अत्र भागग्राहिणाम् अपि काचित् कल्पना स्यात् एवं मया काचित् कथा लेखनीया अस्ति इति। संस्कृतक्षेत्रे तादृशः कश्चन पुरस्कारः अपि आविष्कर्तव्यः अस्ति। ये संस्कृतभाषया कथालेखनं करिष्यन्ति तेषां कृते एतादृशः कश्चन विशिष्टः पुरस्कारः दातव्यः अस्ति। एवं कथायाः संरचनायाम् अस्माकं छात्राः प्रतिभाशालिनः भवेयुः, सिद्धाः भवेयुः इति अस्माकं कुलपतिचरणानां ध्येयं वर्तते। अतः कार्यशालायाः सञ्चालनार्थं ते अनुमतिं दत्तवन्तः। सर्वादौ अहम् अस्माकं विश्वविद्यालयस्य कुलपतिमहोदयेभ्यः नमो वाकं कार्तज्ञं समर्पयामि। अद्यतन सभायाम् अभ्यागतत्वेन अत्र उपस्थिताः महर्षयः डाक्टर् जनार्दन हेगडे वर्याः। एतेषां विषये अहं वक्तुम् असमर्थः अस्मि, यतोहि तेषां वैदुष्यं, तेषां पाण्डित्यं, तेषाम् अनुभवः एतत् सर्वं बहु श्रेष्ठं वर्तते। अथापि तेषां कृते अहं नमोवाकम् अत्र कार्तज्ञम् अर्पयामि। आचार्यान्, निदेशकान्, हंसधर झा महोदयान् प्रार्थये सत्कारं कुर्वन्तु जनार्दन हेगडे महोदयानाम् इति। भवन्तः संस्कृत भारती संस्थायाः जालपुटं गत्वा पश्यन्तु। अनेके ग्रन्थाः रचिताः सन्ति जनार्दन हेगडे महोदयेन एव। विशिष्य बालाः सर्वे श्रीराम इति भवद्भिः श्रुतम् इति मन्ये। मृदपि च चन्दनमस्मिन् देशे बालाः सर्वे श्रीराम इति। कृपया दृष्ट्या अद्य भवन्तः सर्वान् इमे अध्यापितवन्तः। अतः भवत्सु सा प्रेरणा अवश्यं भवेत्। एवमेव अस्माकं परिसरस्य निदेशकाः सर्वविध कार्येषु मार्गनिर्देशनं करिष्यन्ति, अस्मान् प्रेरयन्ति अध्ययने, अध्यापने। एवमेव परिसरस्य प्रोन्नतौ ये कार्यक्रमाः अत्र आयोजनीयाः तत्सर्वं कर्तुम् एते अस्मान् उपदिशन्ति, मार्गनिर्देशनं करिष्यन्ति। सम्प्रति अहं संयोजकान् आदर्श महोदयान् अनुरुन्धे तेषां सत्कारं कुर्वन्तु इति। अस्याः कार्यशालायाः सफलता यदि ईषत् प्राप्ता अस्ति तर्हि तत्र कारणीभूताः अन्येपि अत्र वर्तन्ते। डाक्टर् रवीश महोदयाः अत्र कार्यं कृतवन्तः। कार्यक्रमस्य प्रसारणं वा भवतु अथवा प्रमाणपत्र निर्माणं वा भवतु, विविधेषु सन्दर्भेषु एते सहयोगं कृतवन्तः। तेभ्यः फलप्रदानेन सत्कुर्वन्तु इति निदेशकमहोदयान् अनुरुन्धे। अस्मिन्नेव क्रमे अस्याः कार्यशालायाः संयोजनवेलायां सहकृतवन्तः संयोजकाः विद्वांसः आदर्शमहोदयाः तेषामपि फलप्रदानेन सत्कुर्वन्तु इति निवेदये। अस्य कार्यक्रमस्य अन्तर्जालमाध्यमेन प्रसारणम् आवश्यकं वर्तते, यतोहि अस्माकं विश्वविद्यालये ह्यः अद्य दिनद्वयमपि विरामः अस्ति। अथापि आयुष्मती संयुक्ता अत्र आगत्य सहयोगं कृतवती। अतः तस्याः कृतेपि फलप्रदानेन सत्कुर्वन्तु इति प्रार्थये। एवमेव कार्यालय सदस्यानामपि सहयोगः अत्र अस्माभिः प्राप्तः अस्ति। श्रीमान्
श्रीशमहोदयः अत्र सहयोगं कृतवान्। तस्मै महोदयाय अपि सन्दर्भे अहं कार्तज्ञम् अर्पयामि। एवमेव कार्यालय सदस्येषु मुख्यतया श्रीमन्तः गुरुराजभट्टमहोदयाः अस्माकं कृते सर्वदा सहयोगं कुर्वन्ति। ह्यः अपि उक्तवन्तः एतत् सर्वं भवान् योजयित्वा अत्र मम उत्पीठिकायाः उपरि स्थापयतु, अहम् अग्रिमकार्यं साधयिष्यामि इति ते उक्तवन्तः। तेभ्योऽपि अहम् अस्मिन् अवसरे नमोवाकं कार्तज्ञं प्रकटयामि। एवमेव स्मर्तव्यमस्ति आचार्याणां हरिप्रसादवर्याणाम् एवमेव डाक्टर् वेङ्कटरमण भट्टवर्याणां, यतोहि एतस्य अंकुरभूताः वर्तन्ते, ते एव अंकुरस्य उत्पादनं कृतवन्तः। एवम् अस्य कार्यशालायाः आयोजनं कर्तुं शक्यते, भवान् करोतु इति प्रेरणां दत्तवन्तः। अतः तयोः कृतेपि अहं शुभावसरे कार्तज्ञं विनिवेदयामि। अस्मिन्नेव क्रमे अत्र अनेके विद्वांसः समागताः वर्तन्ते मङ्गलूरुतः एवं बेङ्गलूरुतः। तत्र ह्यः कुञ्चिकाभाषणं विधाय अनुग्रहीतवन्तः डाक्टर् विश्वासमहोदयाः, तेभ्यः अहं कार्तज्ञं प्रकटयामि। एवमेव डाक्टर् शान्तलाविश्वासमहोदयाः अपि अत्र व्याख्यानं कृत्वा अनुगृहीतवत्यः, तासां कृतेपि अहं कार्तज्ञं प्रकटयामि। एवमेव अत्रैव विराजन्ते डाक्टर् उमामहेश्वर महोदयाः, तेभ्योऽपि अहं कार्तज्ञं समर्पयामि। एवम् अन्ये च अस्माकं परिसरीयाः अध्यापकाः अत्र उपस्थिताः, ह्यः अपि आगताः, मार्गदर्शनं च कृतवन्तः, तेभ्यः सर्वेभ्यः अहं कार्तज्ञं समर्पयामि। ये च अत्र भागग्राहिणः वर्तन्ते, अस्माकं परिसरस्य प्राणभूताः छात्राः, तेभ्यः सर्वेभ्यः अपि अहं कार्तज्ञं समर्पयामि। पुनरेकवारं समेभ्यः कार्तज्ञम् उक्त्वा कार्तज्ञ भाषणात् अत्रैव विरमामि। सर्वेभ्यः धन्यवादाः। एकं तु वक्तुमिच्छामि, यदि श्वः कथां लेखिष्यामि इति वदन्ति चेत् कथायामेव उक्तं, कथायाः शीर्षकमस्ति यद्भविष्यो विनश्यति। एवं मा कुर्वन्तु, अद्यैव भवन्तः प्रवृत्तिं प्रदर्शयन्तु। प्रमाणपत्रं तु अग्रे भवन्तः सर्वेपि प्राप्नुवन्ति, तत्र सन्देहो नास्ति। भवतां कृते तत्र लिङ्क् अपि प्रेष्यते, तत्र किञ्चित् भवद्भिः पूरणीयमस्ति, एका कथा लेखनीया अस्ति, पुनश्च वाचनमपि कृत्वा तत्रैव आरोपणीयं, तथा कुजवासराभ्यन्तरे इतोपि दिनद्वयाभ्यन्तरे तत्सर्वं सज्जीकृत्य समूहे प्रसारयामि, तत्र भवन्तः पूरयन्तु, तदा भवतां प्रमाणपत्रम् अत्रैव दीयते, सन्देहः मास्तु। धन्यवादाः। व्यक्तिमप्यपरित्यज्य सर्वेभ्योऽपि धन्यवादान् समर्पितवन्तः अस्माकम् आचार्याः नारायणवैद्यवर्याः, तेभ्यः अपि कार्तज्ञं वयं विनिवेदयामः। आचार्यान् हंसधरझावर्यान् अनुरुन्धे, तेभ्यः अपि फलं प्रदाय धन्यताभावं प्रकटयन्तु इति। पुनरेकवारं भागग्राहिभ्यः सर्वेभ्योऽपि धन्यताभावं प्रकटयामि। एवमेव युगादिपर्वणः सर्वेभ्योऽपि शुभाशयान् वितीर्य राष्ट्रगीतेन सभेयम् अत्रैव समाप्तिमेति सर्वे वयम् उत्थाय गौरवं सूचयामः। गणगण अधिनायक जय हे भारत भाग्य विधाता, पंजाब सिंध गुजरात मराठा द्राविड़ उत्कल बंग, विंध्य हिमाचल यमुना गंगा उज्ज्वल जलधि तरंग, तव शुभ नामे जागे, तव शुभ आशीष मांगे, गाहे तव जय गाथा। जन गण मंगलदायक जय हे भारत भाग्य विधाता, जय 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 हे।